अवाधरात्तात् सर्वतो मां बाहि बाहि समन्तात् त्वं वाङ्मयस्वं चिन्मयः त्वमानन्दमयस्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदितं तत्त्वो जायते सर्वं जगदितं तत्त्वतिष्ठति सर्वं जगदितं त्रैलयमेष्यति सर्वं जगदितं त्रयीप्रच्छेते त्वं भूमिरापो नलो निलो नभः त्वं त्यक्त्वारिवाक्वतानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सुवरो पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः तारेण रुद्धम् एतत्त्वमनुस्वरूपम् गारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्यान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् समुम्मेदा सन्धिः शेषा गणेश विद्या गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं वाजमङ्कुशधारिणम् रथं च वरदम् हस्तैर्बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शोर्पकर्णकं रक्तवातसं रक्तगन्धालिप्ताङ्गौ रक्तपुष्पैः सुपूजितम् कल्पितं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परो एवं ध्यायति यो नित्यं स योगे योगिनां वरः नाथपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः महागणाधिपतये नमः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्धाचमनीयं समर्पयामि महागणाधिपतये नमः स्त्रार्थान् समर्पयामि महागणाधिपतये नमः उपवीतार्थमक्षतानीं समर्पयामि द्वारां दुर्गृहानित्यपुष्टाङ्गरेशिने ईश्वरीगुं सर्व उदानं ताविभोपह्वये श्रियं महागणाधिपतये नमः श्रीगन्धान् धारयामि आयने ते परायणे दूर्वारोहन्तु पुष्पिणीः गृहाश्च पुण्डरीकाणि समुद्रस्य गृहायने महागणाधिपतये नमः अलङ्करणार्थमक्षतान् समर्पयामि ओम सुमुखाय नमः ओम एकदन्ताय नमः ओम कपिलाय नमः ओम गजकर्णिकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः गणाधिपाय नमः ओम धूमकेतवे नमः गणाध्यक्षाय नमः ओम बालचन्द्राय नमः ओम गजाननाय नमः ओम वक्रतुण्डाय नमः ओम एकदन्ताय ओम शूर्पकर्णाय नमः ओम हिरम्बाय नमः ओम स्कन्दपूर्वजाय नमः सर्वसिद्धिप्रदायकाय नमः महागणाधिपतये नमः परिमलपत्रपुष्पाक्षतानि समर्पयामि धूपम् ఇక్కడ వద్దు గీడ కావాలి